ओम लक्ष्मीर्मेला पुष्टि गौरी तुष्टिर्प्रभातुते एता विपाहितनुरी अष्टाविर्मां सरस्वती सरस्वत्यै नमो नित्यं भद्रकाल्यै नमो नमः वेद वेदान्त वेदांग विद्यास्थानेभ्य एव च माता स्वदीय पदपङ्कज भक्तियुक्तां ये त्वां भजन्ति निखिलानपरान् विहाय ते निर्जरात्मनिहयान्ति कलेवरेण भुवन्निवायुगगनां भुवि निर्मितेन व्यासवन्दनं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वासिष्ठाय नमो नमः नमोऽस्तुते व्यासविशालबुद्धे पुल्लारविन्दाय तपात्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमया प्रदीप प्रज्वालितो ज्ञानमया प्रदीप साधनानि पवित्रीकरणम् ॐ पुनादिते परिस्तुतं सोमध्वं सूर्यस्य वारेण शान्तधारण ॐ पुनन्तु महादेव जनाः पुनन्तु मनसाय पुनन्तु विश्वाभूतानि जातवेदाः ओम यत्ते पवित्रमग्ने विततमन्तर ब्रह्मतेन अनात्मा ओम पवमानस्सो अर्जनः पवित्रेण विचर्षति यः होता स पुनात्मा ओम उमाभ्यां देव सविता पवित्रेण सवेन च मां पुनीश्वरः मङ्गलाचरणम् ओम भद्रं कर्णे विष्णुयामदेव भद्रं पश्येमाचवीर्ययत्राः श्रियैरङ्गैः व्यशेमहि देवहितं यदायुः ओम कर्णे विष्णुयामदेव भद्रं पश्येमाचवीर्ययत्राः पवित्रीकरणम् ओम अपवित्रो पवित्रो वा सर्वावस्थानगतोऽपि वा यस्मरे पुण्डरीकाक्षाय नरसुचिते ओम पुनातु पुण्डरीकाक्ष पुनातु पुण्डरीकाक्ष पुनातु आचमनम् ओम नमोस्तनमसि स्वाहा ओम नमोस्तनमसि स्वाहा ओम सत्यं यशस्वी मैत्रीयतां स्वाहा शिखावन्दनम् ओम चिद्रूपी महामाये दिव्यतेजसमन्विते इष्टदे विशिखा मध्ये तेजो वृद्धिं पुरुष्यमे तेजो वृद्धिं पुरुष्यमे प्राणायामः ओम भूर्भुवः भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यं सत्यम् ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम आपो ज्योतिरसोऽन्तरं ब्रह्मोर्भुवस्सरो ओम आमे आस्यस्तु ओम नमोर्मे कामस्तु ओम सुरवर्मे चक्षुरस्तु ओम कर्णयोर्मे श्रोत्रमस्तु ओम बाहोर्मे बलमस्तु ओम भूयोर्मे ओजोऽस्तु ओम नष्टानि देहानि तनुसर्वाणि शासन्तु पृथ्वी पूजनम् ओम पृथ्वीत्वयादिता लोका देवी त्वं विष्णुना कृता पंचदारयम्
पुरुषासनं परिणं पुरुषासनं संकल्पः ओम विष्णु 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 श्रीमद्भगवतो महाविष्णु प्रमाणस्य श्री ब्रह्मणो द्वितीय परागे श्री श्रीकल्पे वैवस्वतमन्वन्तरे पूर्वमे जम्बूद्वीपे भरतवर्षे भरतखण्डे आर्यावर्तैकदेशान्तर्गते श्रीक्षेत्रे वानप्रस्थाश्रमस्तरे श्रीनर्मदेश्वरस्वामी आलयकार्यणे क्रोधिनाम संवत्सरे दक्षिणाय शरदृतौ भाद्रपदमासे आश्विनमासे शुक्लपक्षे पंचम्यां सोमवासरे नक्षत्रयोगे कर्णे वंशीयां विहितायां गोत्रौ हिमाचलतः गोत्रौ नाम सत्प्रवृत्ति संवर्धनाय विश्वरूपी विमोचनाय भोगकल्याणाय आत्मकल्याणाय वातावरण प्रचाराय विभवविजय कामनापूर्णेय ब्रह्मपुरुषार्थं करिष्ये अस्मिन् प्रयोजनाय चार्याय आवाहित देवता पुण्यं पुण्यकर्मसम्पादनार्थं संकल्पमहं करिष्ये जनार्दनम् ओम चंद्रस्य महापुण्यं पवित्रं पावनाशनं आदामुहते नित्यं लक्ष्मी तिष्ठति सर्वदा लक्ष्मी तिष्ठति सर्वदा दक्षासूतं ओम दीक्षामाप्नोति दक्षिणां श्रद्धामाप्नोति श्रद्धया सत्यमाप्यते श्रद्धया सत्यमाप्यते ओम भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम तत्त्वायां ब्रह्मणां वन्दमानस्तदास्ते यमानो अग्निः अयमानो वरेण गोपुरुषत्वं समान आयुर्प्रणोति ओम नमो युधिर्षदामाद्यस्य बृहस्पतिर्यज्ञत्वं सर्वपरिष्ठं यज्ञत्वं सवितं ददातु विश्वे देवायमानतमो प्रतिष्ठा ओम वरमाय आवाहयामि स्थापयामि गन्धाक्षतं पुष्पाणि धूपं दीपं नैवेद्यं समर्पयामि ओम कलशदेवताभ्यो नमः कलशपातना ओम कलशस्य मुखे विष्णु कंठे रुद्रस्समाश्रिता मूले तस्थितो ब्रह्मा मध्ये मातृगणाश्रिता पुरुषं सागरस्तरे सप्तद्वीपावसुन्धरा ऋग्वेदो यजुर्वेदः सामवेदो अथर्वणः अङ्गस्तसहिता सर्वे कलशानुसमास्थिते अग्रगायत्री सावित्री कामदेवोष्टिकलेशः वैमिष्टन्ति भूतानि वैप्राणाहतिष्ठिता शिवस्वयं ममेवासि विष्णुश्चन्द्रप्रजापति आदित्यावसमो रुद्र विश्वे देवासनैकता वैमिष्टन्ति सर्वे जगत्कामफलप्रदा तत्प्रसादान्नं यज्ञं कर्तुमेव सायुज्यं गुरुवे देव प्रसन्नो भव सर्वदा प्रसन्नो भव सर्वदा दीपपूजनम् ओम अग्निज्योतिर्ज्योतिरग्ने स्वाहा ओम अग्निमज्जो ज्योतिर्मज्जो
स्वाहा ओम अग्निर्ज्योतिर्ज्योतिसूर्य स्वाहा ओम सूर्यो ज्योतिर्वज्र स्वाहा ओम ज्योतिसूर्य सूर्यो ज्योति स्वाहा ओम गुरु ब्रह्मा गुरुदेवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमोस्तु गुरुश्रद्धाय श्रद्धा प्रज्ञायिताय च ओम श्री गुरवे नमः आवाहयामि ध्यायामि ततो नमस्कारं करोमि ओम आयात वरदे ओम शिवाय नमः आवाहयामि ध्यायामि ध्यायामि ततो नमस्कारं करोमि ओम ओम पुष्करादितीर्थानि गंगाभ्यासन्तस्तदा आगच्छन्तु पवित्राणि पूजाकाले सदा मम ओम ब्रह्मामुरारी त्रिपुरान्तकारी भानु शशिभूमिसुतो बुधश्च गुरुश्च शुक्रा शनिराहुकेतव सर्वे शान्तिकरा भवन्तु ओम गौरी पद्मा शची वेदा सावित्री जया जया देवसेना सदा स्वाहा माधव लोकमातर ओम पुष्टिष्ठला पुष्टि आत्मना कुलदेवता गणेशेनाधिकारेण रुद्रौ पूजश्च षोडश ओम कीर्तिलक्ष्मी धृतिर्मेधा सिद्धिप्रज्ञा सरस्वती मांगल्ये शुक्रपूज्यश्च सप्तैका विद्यमातर ओम नागकृष्णसमारूढं शूलहस्तमहाबलं काकालनायकं देवं वासुदेवं नमाम्यहम् ओम क्षेत्रपालं नमस्यामि सर्वारिष्टनिवारणम् अस्य यागस्य सिद्ध्यर्थं पूजयाराधितामय सर्वदेव नमस्कारः ओम सिद्धिबुद्धिसहिता श्रीमन्महागणाधिपतये नमः ओम लक्ष्मीनारायणाभ्यां नमः ओम महेश्वराभ्यां नमः ओम वाणीहिरण्यगर्भाभ्यां नमः ओम शचीपुरन्दराभ्यां नमः ओम मातापितृगणनमनेभ्यो नमः ओम कुलदेवताभ्यो नमः ओम इष्टदेवताभ्यो नमः ओम रामदेवताभ्यो नमः ओम स्थानदेवताभ्यो नमः ओम वासुदेवताभ्यो नमः ओम सर्वेभ्यो देवेभ्यो नमः ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः ओम सर्वेभ्यो स्त्रीभ्यो नमः ओम एककर्मप्रदान श्री गायत्री देव्यै नमः ओम पुण्यं पुण्याहं दीर्घमायुरस्तु षोडशोपचार पूजनम् ओम सर्वेभ्यो देवेभ्यो नमः आवाहयामि स्थापयामि आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि यज्ञोपवीतं समर्पयामि गन्धं विलेपयामि अक्षतां समर्पयामि धूपम् आज्ञापयामि दीपं दर्शयामि नैवेद्यं निवेदयामि ताम्बूलपूर्तिं फलानि समर्पयामि सर्वभागे अक्षरां समर्पयामि वसो नमः ददामि गर्भदमामि प्रजामि गर्भदम् ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्षो हविष्यदेवि
स्वस्ति नो बृहस्पतिर्ददातु ॐ पय पृथिव्यां पय ओषधीषु पयो युजं प्रविशेषयोधा वयस्वती सन्तु मह्यम् ॐ विष्णोर्राजवशविष्णोः स्नग्नेशो विष्णोः सूर्यसि विष्णो ध्रुवसि वैष्णवमसि विष्णवे ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वारुणो देवता ॐ जौ शान्ति अन्तरिक्षत्वं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्तिः ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः समाना शान्तिरेवि ॐ विश्वानि देव सवितरदुरितानि कलास्व भद्रं तन्नास्व ॐ शान्ति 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 सर्वारिष्टशान्तिर्भवतु रक्षाविधानम् ॐ मूले रक्षसुवाराः आग्नेयं गन्धर्वः दक्षिणे पद्मनाभस्तु नैऋत्यां मधुसूदन पश्चिमे चैव गोविन्दो वायव्यां तु जनार्दन उत्तरे श्रीपति रक्षे ऐशान्यां श्रीमहेश्वर ऊर्ध्वं रक्षतु दातारो यदोहं गच्छ रक्षतु अनर्थमस्ति यत्स्थानं रक्षद्वेषो मम कृतु अपसर्पन्तु ये भूता भूमिसंस्कृता ये भूता विघ्नकर्तारः ते गच्छन्तु शिवाज्ञया अपक्रामन्तु भूतानि पिशाचा संवतो सर्वेषां विरोधेन यज्ञकर्मसमारभे अग्निस्तापनम् అమ్మ అది పట్టుకోండి అయ్యగారు ఉన్నారు చిరంజీవులు అయ్యగారు ॐ भूर्भुवस्वः ॐ भूर्भुवस्वः धिवहुम्न पृथिवीवरिम्न तस्यास्ते पृथिवी एवयजरि पृष्ठे अग्निनादमन्नाध्यायादरे आग्निं दूतं पुरोगते अव्यवाहमुपप्रदे देवाम् आसादयारिह ॐ अग्नये नमः आवाहयामि स्थापयामि ध्यायामि गन्धाक्षरं पुष्पाणि धूपं दीपं नैवेद्यं समर्पयामि ॐ ब्रह्माण्डं दीप्तिकरं विशालं रत्नाप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखाक्षयकारणं च पुनातुमां तत्सवितुर्वरेण्यं यन्मातरं यन्मातरं देवगणैः पूजितं विप्रैस्तुतं मानवोक्तिगोविन्दं तं देवदेवं प्रणमामि भर्गं पुनातु मां तत्सवितुर्वरेण्यं यन्मातरं ज्ञानगणात्परम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समास्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मातरं प्रबोधं धर्मस्य प्रवृत्तिं कुरुते जनानां यन्मातरं वेदविदो वदन्ति यन्मातरं वेदविदोपगीतं यज्ञोगिनयोगपदानुगम्यं तत्सर्ववेदं प्रणमामि दिव्यं पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं पावन् प्रणवो देवसविता पावन् प्रणवो देवसविता भगवान की जय। जय
जय भारत माता की जय अस्मिन् सरस्ते अद्युक्तरस्मिन् विश्वे देवाय नमश्च श्रीरङ्गा समिदानम् ॐ अनन्तैर्मा आत्मा वेदस्ते वेदस्य वर्तस्वचेतवर्तय तासां भल्या ससुरित्वप्रवर्तते अन्नादेव समेदया ओम संविधाने ओम सुसविताय ओम तीव्रं योगम अन्नये यातने दसे स्वाहा इदमन्नये यातने दसे नमः ओम तंकासनिर्विरयोम देवमत्सयामसि बृहद्योताय विष्णय स्वाहा भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा
गायत्री दन्न मम स्वः सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा इदं गायत्री दन्न मम स्वः सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा इदं गायत्री दन्न मम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा इदं गायत्री दन्न मम भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा इदं गायत्री दन्न मम सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा इदं गायत्री दन्न मम सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा इदं गायत्री दन्न मम भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा इदं गायत्री दन्न मम ॐ भूर्भुवः स्वः सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा इदं गायत्री दन्न मम सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते स्वाहा ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते स्वाहा ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते स्वाहा ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते स्वाहा इदं गौरीदेव्यै नमः ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते स्वाहा इदं गौरीदेव्यै नमः ॐ नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदास्ते महालक्ष्मी नमोस्तुते स्वाहा इदं महालक्ष्म्यै नमः नमस्ते गरुडारूढे भुवनासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमोस्तुते स्वाहा इदं महालक्ष्म्यै नमः सर्वज्ञे सर्ववरे सर्वदुष्टभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमोस्तुते स्वाहा इदं महालक्ष्म्यै नमः बुद्धिप्रदे देवी बुद्धिमुक्तिप्रदायिनी मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते स्वाहा इदं महालक्ष्म्यै नमः आद्यन्तरिके देवी आदिशक्ति महेश्वरी योगक्ते योगसम्भूते महालक्ष्मी नमोस्तुते स्वाहा इदं महालक्ष्म्यै नमः स्थूल सूक्ष्मे महारौद्रे महाशक्ति महोदये महापापहरे देवी महालक्ष्मी नमोस्तुते स्वाहा इदं महालक्ष्म्यै
नमस्ते देवी परब्रह्मस्वरूपिणी परमेश्वरी जगन्माता महालक्ष्मी नमोस्तुते स्वाहा इदं महालक्ष्मी चैदं नमः श्वेतांबरधरे देवी नानालङ्कारभूषिणे जगस्तिने जगन्माता महालक्ष्मी नमोस्तुते स्वाहा इदं महालक्ष्मी चैदं नमः महालक्ष्मस्तकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा स्वाहा इदं महालक्ष्मी चैदं नमः एककाले पठे नित्यं महापापविनाशनं विकालं यः पठे नित्यं प्रधान्यसमन्वितं विकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मी पठे नित्यं प्रसन्ना वरदा शुभा स्वाहा इदं महालक्ष्म्यै इदं नमः पाताय प्रतिमोदितां भगवतां नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्देशिनीं स्वाहा अथ चतुर्थोऽध्यायः परब्रह्मगीता ॐ श्रीकृष्ण परब्रह्मणे नमः श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः ज्ञानसंन्यासयोगः श्रीभगवानुवाच इमं विपस्सते योगं भगवानहं व्ययम् इदं वासुदेवाय इदं नमः इमं विवस्वते योगं इदं वासुदेवाय इदं नमः एवं परम्परार्थम् इमं राजर्षयो विदुः सकाले नेहमहता योगो नष्टः परतपः स्वाहा इदं वासुदेवाय इदं नमः सैवायं मया वीर्य योगं प्रोक्तं पुरातनः वाक्रोऽसि मे सखा चेति रहस्यं एतदुत्तमं स्वाहा इदं वासुदेवाय इदं नमः अर्जुन उवाच अहं भवतो जन्म परं जन्म विवस्वतः कथमेतद्जानीयां त्वमादौ प्रोक्तवानिति स्वाहा इदं वासुदेवाय इदं नमः श्रीभगवानुवाच बहूनि मे चैतानि जन्मानि तव चार्जुन तानहं वेद सर्वाणि न त्वं वेत्थ परं तप स्वाहा इदं वासुदेवाय इदं नमः इदं वासुदेवाय इदं नमः इदं वासुदेवाय इदं नमः विनाशाय चतुष्कृतां कर्म संस्थापनार्थाय सम्भवामि युगे युगे स्वाहा इदं वासुदेवाय इदं नमः जन्म कर्म च मे दिव्यम् एकं यो वेत्ति तत्त्वतः जन्मादेहं पुनर्जन्म नैति मामेति सोऽर्जुन स्वाहा इदं वासुदेवाय इदं नमः मन्मया मामुपाश्रितः बाहो ज्ञानतपसा भूतामत्पावमानतः इदं वासुदेवाय इदं नमः रामात्मज्ञते रामं तदैव भजाम्यहम्
वासुदेवाय इदं नमः अक्षरकर्मः सिद्धिं यजन्ते देवता क्षिप्रं हिमांसे लोके सिद्धिर्भवति कर्मजा स्वाहा इदं वासुदेवाय इदं नमः साधुवर्णमया सृष्टं गुणकर्मविभागः तस्य कर्तारमहिमा विद्यकर्तारमव्ययं स्वाहा इदं वासुदेवाय इदं नमः नमः कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां यो विजानाति कर्मभिर्न सपद्यते स्वाहा इदं वासुदेवाय इदं नमः एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरुकर्मैव तस्मात् पूर्वतरं कृतं स्वाहा इदं वासुदेवाय इदं नमः किं कर्म किमकर्मेति कवयोपश्रमोहितः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभा स्वाहा इदं वासुदेवाय इदं नमः कर्मणो न विमोक्तव्यं भोक्तव्यं च विकर्मणः अकर्मणश्च भोक्तव्यं गहना कर्मणो गतिः स्वाहा इदं वासुदेवाय इदं नमः कर्मण्यकर्मयः पश्येत् अकर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् स्वाहा इदं वासुदेवाय इदं नमः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निरग्रहर्माणः तमाहु पण्डितं बुधा स्वाहा इदं वासुदेवाय इदं नमः यत्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यानि प्रवृत्तोऽपि नैव किञ्चित् करोति सः स्वाहा इदं वासुदेवाय इदं नमः विराजीयतचित्तात्मा सर्वपरिग्रहः शारीरमेव बलं कर्म कुर्वन्नाप्नोति किल्बिषं स्वाहा इदं वासुदेवाय इदं नमः यत्कृष्णानामसन्तुष्टो गङ्गातीतो विमत्सरः समसिद्धासिद्धौ च कृत्वा विनिवर्त्यते स्वाहा इदं वासुदेवाय इदं नमः गतसङ्गत्यमुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतत्कर्म समग्रं प्रविलीयते स्वाहा इदं वासुदेवाय इदं नमः याजन्ये संयमाग्निषु जुह्वति यक्षादि विषयाजस्य इन्द्रियाग्निषु जुह्वति स्वाहा इदं वासुदेवाय इदं नमः सर्वाणीन्द्रियकर्माणि प्राणकर्माणि च परे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते स्वाहा इदं वासुदेवाय इदं नमः द्रव्ययज्ञ योगयज्ञस्तथा परे स्वाध्यायज्ञानयज्ञश्च स्वाहा इदं वासुदेवाय इदं नमः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगते कृत्वा प्राणायामपरायणाः स्वाहा इदं वासुदेवाय इदं नमः अपरे नियताहारः प्राणान् प्राणेषु जुह्वति सर्वे ते यज्ञविदो यज्ञश्च विगतवचसः स्वाहा इदं वासुदेवाय इदं नमः यज्ञशिष्टानुष्ठितो याति ब्रह्म सनातनः प्रायं लोकोऽस्य यज्ञस्य कुतोऽन्यक्षुतमः स्वाहा इदं वासुदेवाय इदं नमः एवं बहुविधा यज्ञा विदधा ब्रह्मणोगे एवं ज्ञात्वा विमुच्यते स्वाहा इदं वासुदेवाय इदं नमः श्रेयान् द्रव्यमयातेन ज्ञानयज्ञपरन्तरः सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते स्वाहा इदं वासुदेवाय इदं नमः तद्विद्युप्रणिपातेन वैप्रश्यसेवाया उपदेशन्ति ज्ञानं ज्ञानिनस्तत्तदर्शिनः स्वाहा इदं वासुदेवाय इदं नमः यज्ञात्मानपुनर्मोहम् एवं यास्यति पाण्डवः
येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यतो हि स्वाहा इदं वासुदेवाय नमः अग्निते सविभावेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव रुधिरं सन्तरिष्यति स्वाहा इदं वासुदेवाय इदं नमः ज्ञानाग्नि सर्वकर्माणि भस्मात् कुरुते तदा स्वाहा इदं वासुदेवाय इदं नमः नहि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दते स्वाहा इदं वासुदेवाय इदं नमः श्रद्धावते ज्ञानं तत्परं संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति स्वाहा इदं वासुदेवाय इदं नमः अन्यश्च श्रद्धदानश्च संशयात्मा विनश्यति मायं लोकोऽस्ति न सरलो इदं वासुदेवाय इदं नमः योगसंस्यस्य कर्माणां ज्ञानसंचिन्नसंशयम् आत्मसंलग्नकर्माणि निबध्नन्ति धनञ्जय स्वाहा इदं वासुदेवाय इदं नमः तस्मात् ज्ञानसम्भूतं पृष्ठं ज्ञानासिनं पुनः निष्प्रैनं संशयं योगम् आत्मयोगचित्तभारत स्वाहा इदं वासुदेवाय इदं नमः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः इदं वासुदेवाय इदं नमः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः स्वाहा इदं वासुदेवाय इदं नमः ॐ श्रीकृष्ण परब्रह्मणे नमः श्रीमद्भगवद्गीता पञ्चमोऽध्यायः कर्मसन्न्यासयोगः अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संसदि यस्यैतयोरेकं तन्मे ब्रूहि सुनिश्चितं स्वाहा इदं वासुदेवाय इदं नमः श्रीभगवानुवाच सन्न्यासं कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासः कर्मयोगो विशिष्यते स्वाहा इदं वासुदेवाय इदं नमः ध्येयस्य नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते स्वाहा इदं वासुदेवाय इदं नमः साङ्ख्ययोगौ पृथक्बालः प्रवदन्ति न पण्डितः एकमभ्यासितः सम्यक् उभयोर्विन्दते फलं स्वाहा इदं वासुदेवाय इदं नमः यस्याङ्ख्यैकाग्रेष्टानं तद्योगैरभिगम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति स्वाहा इदं वासुदेवाय इदं नमः सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्म प्रतिदेनाधिगच्छति स्वाहा इदं वासुदेवाय इदं नमः योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते स्वाहा इदं वासुदेवाय इदं नमः नैव किञ्चित् करोमीति युक्तो मन्येत सत्त्वरित् पश्यन् शृण्वन् सुसन्दिग्धम् अष्टं गच्छन् स्वकर्मवत् स्वाहा इदं वासुदेवाय इदं नमः प्रथमं निःश्रुतं गृह्णन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति कारयन् स्वाहा इदं वासुदेवाय इदं नमः ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रमिवाम्बसा स्वाहा इदं वासुदेवाय इदं नमः कायेन
इदं वासुदेवाय नमः युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैतिके अयुक्तकामकारेण फले सक्तो निबध्यते इदं वासुदेवाय नमः सर्वकर्माणि मनसा संन्यास्यास्ते सुखं वशी नवद्वारे भुवे देहि नैव पूर्वं न कारयन् इदं वासुदेवाय नमः न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते स्वाहा इदं वासुदेवाय नमः आदत्ते कश्चिदं पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः इदं वासुदेवाय नमः ज्ञानेन तु तदज्ञानं येषामाश्रितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं स्वाहा इदं वासुदेवाय नमः तद्बुद्धया सदात्मानं तन्निष्ठा तत्परायणः गच्छन्ति पुनरावृत्तिं ज्ञाननिर्धूतकल्मषः इदं वासुदेवाय नमः विद्याविनयसम्पन्ने ब्राह्मणे कविहस्तिनि शुचे कष्टभागे च पंडितः समदक्षिणः इदं वासुदेवाय नमः इहैव दैविकस्तत्त्वो येषां सौम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि केशितः इदं वासुदेवाय नमः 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 लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषः छिन्नद्वैतायतात्मानः सर्वभूतहिते रताः इदं वासुदेवाय नमः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अहितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां इदं वासुदेवाय नमः यस्यां कृत्वा बहिर्वाक्यं चक्षुर्जन्मान्तरे भ्रुवो प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणो इदं वासुदेवाय नमः यतेन्द्रियमनोबुद्धि निर्मोक्षपरायणः विगतेच्छाभयक्रोधो यः सदा मुक्त एव सः इदं वासुदेवाय नमः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यते इदं वासुदेवाय नमः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः इदं वासुदेवाय नमः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं वासुदेवाय नमः ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः आत्मसंयमयोगः श्री
वासुदेवाय नमः यं संन्यास अतश्रेष्ठोऽध्यायः आत्मसंयमयोगः श्रीभगवानुवाच अनाश्रितकर्मफलं कार्यकर्म करोति यः स सन्न्यासी च योगी च निरतिर्न चाक्रिया इदं वासुदेवाय इदं नमः योगं तं विद्धि पाण्डव संकल्पो योगी भवति कश्चन इदं वासुदेवाय इदं नमः आरुरुक्षो मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव युज्यं कारणमुच्यते इदं वासुदेवाय इदं नमः यदा हिनेन्द्रियार्थेषु न कर्म संसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते इदं वासुदेवाय इदं नमः इदं वासुदेवाय इदं नमः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुः इदं वासुदेवाय इदं नमः जितात्मना तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः इदं वासुदेवाय इदं नमः ज्ञानविज्ञानसमुत्थात्मा ऊहस्थो विजितेन्द्रियः युक्तैर्युज्यते योगी समलोष्टाशुकाञ्चनः इदं वासुदेवाय इदं नमः स्वमानिद्राविदासीन मध्यस्तस्ते च बन्धुषु साधुष्वपितपापेषु समबुद्धिर्विशिष्यते इदं वासुदेवाय इदं नमः योगी युञ्जीत सततम् आत्मानं प्रहसिष्ठितः एकाकीयतचित्तात्मा निराशीलतरेन्द्रः इदं वासुदेवाय इदं नमः सुशौदेशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छितं नातिनीचं तेनाजिनकुशोत्तरं स्वाहा इदं वासुदेवाय इदं नमः तैत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रिया उपविश्यासने युज्य योगमात्मविशुद्धये स्वाहा इदं वासुदेवाय इदं नमः समकाययति वक्रीवं धारयन्नचलं स्थिरः तन्प्रेत्य नासिकाग्रं पुंगं विसज्जानवलोकयन् स्वाहा इदं वासुदेवाय इदं नमः प्रशान्तात्मा विगतभि ब्रह्मचारि प्रतिष्ठितः मनः संयम्य मच्चित्तो युक्तासीनमत्परः स्वाहा इदं वासुदेवाय इदं नमः युजयदेवं सदात्मानं योगी नियतमानसः शान्तिर्निर्वाणपरमां मत्संस्थामधिगच्छति स्वाहा इदं वासुदेवाय इदं नमः नाट्यस्तु योगोऽस्ति न चैकान्तमनस्ततः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन स्वाहा इदं वासुदेवाय इदं नमः युक्ताहारविहारस्य युक्तचेतस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः इदं वासुदेवाय इदं नमः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्तैर्युज्यते तदा स्वाहा इदं वासुदेवाय इदं नमः यदा दीपो निवासस्तु लेखतेषु महासुता योगिनो यतचित्तस्य युज्यतो योगमात्मनः स्वाहा इदं वासुदेवाय इदं नमः यतो परमते चित्तं निरुद्धं योगसेवयः यत्र चैवात्मनात्मानं पश्यन्नात्मनि दृश्यते स्वाहा
इदं वासुदेवाय इदं नमः सुखमत्यर्पिकं यत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चरति तत्त्वतः स्वाहा इदं वासुदेवाय इदं नमः यं लब्ध्वा चापरं लाभं मन्यतेनादिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचार्यते स्वाहा इदं वासुदेवाय इदं नमः तं विद्या दुःखसंयोगं वियोगं योगसंज्ञितं सनिच्छेन योक्तव्यो योगो निर्विण्णचेतसः इदं वासुदेवाय इदं नमः सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः स्वाहा इदं वासुदेवाय इदं नमः शनैः शनैरुपरमे बुद्ध्या त्रुटिकृतीतया आत्मसंस्थापनं कृत्वा न किञ्चित् विचिन्तयेत् स्वाहा इदं वासुदेवाय इदं नमः यतो यतो निश्चरति अगच्छञ्चलमस्थिरं ततस्ततो नियम्येत आत्मन्येव वसन्नयेत् स्वाहा इदं वासुदेवाय इदं नमः प्रशान्तमनसं येनं योगिनं सुखमुत्तमं वैदिशान्तरजसं ब्रह्मभूतमकल्मषं स्वाहा इदं वासुदेवाय इदं नमः युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते स्वाहा इदं वासुदेवाय इदं नमः सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः स्वाहा इदं वासुदेवाय इदं नमः यो मां पश्यति सर्वत्र सर्वत्र मयि पश्यति तस्याहं न प्रणश्यामि तद्मे न प्रणश्यति स्वाहा इदं वासुदेवाय इदं नमः सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वदा वर्तमानोऽपि स योगी मयि वर्तते स्वाहा इदं वासुदेवाय इदं नमः आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः स्वाहा इदं वासुदेवाय इदं नमः अर्जुन उवाच योऽयं योगस्वया प्रोक्तं साम्येन मधुसूदन एतस्याहं न पश्यामि निश्चलत्वादिना इदं वासुदेवाय इदं नमः चञ्चलं किमनकृष्ण प्रमादिबलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं स्वाहा इदं वासुदेवाय इदं नमः श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं जलम् अभ्यासेन च कौन्तेय वैराग्येन च गुह्यते स्वाहा इदं वासुदेवाय इदं नमः संशयात्मना योगो दुष्प्रापैर्विमतिर्हि पश्चात्मना तु यतता चेतो वातुर्वायतः स्वाहा इदं वासुदेवाय इदं नमः सुगुरुवाच अयैश्चर्योपेतो योगाचरितमानसः अप्राप्य योगसंसिद्धिं कामरतिं कृष्ण गच्छति स्वाहा इदं वासुदेवाय इदं नमः कच्चिन्नो भयविभ्रष्ट छिन्नाभ्रमिव पश्यति अप्रतिष्ठो महाबाहो विमूढो ब्राह्मणः पथि स्वाहा इदं वासुदेवाय इदं नमः एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः इदं वासुदेवाय इदं नमः श्रीभगवानुवाच आत्मनैवेशनामुक्ता विनाशस्तस्य विद्यते न हि कल्याणदुःखचित् दुर्गतिं तात गच्छति स्वाहा इदं वासुदेवाय इदं नमः प्राप्य पुण्यमुखां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां देवी योगभ्रष्टो विजायते स्वाहा इदं वासुदेवाय इदं नमः कुले भवति दीपकम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं स्वाहा
इदं वासुदेवाय इदं न मम तत्र सम्पत्ति संयोगं लभते पौरकेहिकं यतते ततो भूया संसिद्धं कुरुनन्दन स्वाहा इदं वासुदेवाय इदं न मम पूर्वाभ्यासेन तेनैव कीर्तेयमशोऽपि सः विज्ञासुरभियोगस्य यत्र ब्रह्मादिवर्तते स्वाहा इदं वासुदेवाय इदं न मम प्रयत्नान्यमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिं स्वाहा इदं वासुदेवाय इदं न मम तपस्विद्योगिको योगी ज्ञानिभ्यो विमतोऽधिकः कर्मभ्यश्चाधिको योगी तस्मात् योगी भवार्जुन स्वाहा इदं वासुदेवाय इदं न मम योगिनामपि सर्वेषां मद्गतेनान्तरात्मनः श्रद्धावान् मां तमे युक्ततमो मतः स्वाहा इदं वासुदेवाय इदं न मम योगिनामपि सर्वेषां मद्गतेनान्तरात्मनः श्रद्धावान् भजते यो मां तमे युक्ततमो मतः स्वाहा इदं वासुदेवाय इदं न मम ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयमयोगो नाम ॐ वासुदेवाय इदं न मम अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः स्वाहा इदं वासुदेवाय इदं न मम श्री कृष्ण परब्रह्मणे नमः अथ सप्तमोऽध्यायः ज्ञान विज्ञान योगः श्री भगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समर्थं मां यथा ज्ञास्यसि सद्गुरुः स्वाहा इदं वासुदेवाय इदं न मम ప్రేమక మంత్రం 5 సార్లు రెండు చదివే కదా నిన్న చదివిన 4 చదివి ఇవాళ 2 ఓం శ్రీ కృష్ణ పరబ్రహ్మణే నమః శ్రీమద్భగవద్గీతా మహాత్మ్యం సర్వే దేవాచర్చయో योगिना पन्नगाक्षये गोपालगोपिकामापि नारदोत्तमवार्षदै स्वाहा देवाय इदं न मम महायोगायते दीर्घं यत्र गीता प्रवर्तते यत्र गीता विचारश्च पठनं पाठनं स्मृतं स्वाहा इदं वासुदेवाय इदं न मम गीताश्रयोऽहं दिशामि गीता मे चोत्तमं गुरुं गीता ज्ञानमुपाश्रित्य त्रिलोकान् पालयाम्यहं स्वाहा इदं वासुदेवाय इदं न मम గీతా మే పరమా విద్య బ్రహ్మ రూపాన సంశయ అర్థమాత్రాక్షరా నిత్య इदं वासुदेवाय इदं न मम ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాన్ మృత్యోర్మృత్యుయమామృతాత్ స్వాహా इदं మహామృత్యుంజయాయ నమః ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాన్ మృత్యోర్మృత్యుయమామృతాత్ స్వాహా इदं महामृत्युञ्जयाय इदं नमः ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాన్ మృత్యోర్మృత్యుయమామృతాత్ స్వాహా इदं महामृत्युञ्जयाय इदं नमः ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ
बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा वीरमहामृत्युञ्जयाय नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा वीरमहामृत्युञ्जयाय ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा वीरमहामृत्युञ्जयाय नमः ॐ प्रखरप्रज्ञाय विद्महे महाकालाय धीमहि तन्नो श्रीराम शर्मा प्रचोदयात् स्वाहा श्रीराम शर्माय नमः ॐ सजल श्रद्धाय विद्महे महाशक्त्यै च धीमहि तन्नो भगवती प्रचोदयात् स्वाहा भगवत्यै नमः ॐ निरञ्जनाय विद्महे निराभासाय धीमहि तन्नो श्रीनिवास प्रचोदयात् स्वाहा ॐ नारायणाय विद्महे जटाधराय धीमहि तन्नो नर्मदेश्वर प्रचोदयात् स्वाहा ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नो शास्त्र प्रचोदयात् स्वाहा शास्त्राय नमः ॐ अत्रिविष्णाय विद्महे अवधूताय धीमहि तन्नो दत्ता प्रचोदयात् स्वाहा दत्ताय नमः ॐ पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुख प्रचोदयात् स्वाहा षण्मुखाय नमः ॐ साईश्वराय विद्महे शिरडीनिवासाय धीमहि तन्नो साई प्रचोदयात् स्वाहा साईश्वराय नमः ॐ आदित्याय च सोमाय मंगलाय बुधाय च गुरु शुक्र शनिश्चरावे केतवे नमः स्वाहा इदमादित्यानाग्रा देवताको इदं नमः ॐ आदित्याय च सोमाय मंगलाय बुधाय च गुरु शुक्र शनिश्चरावे केतवे नमः स्वाहा आदित्याय ओम आदित्याय सोमाय मंगलाय बुधाय च गुरु शुक्र शनिश्चरावे केतवे नमः स्वाहा इदमादित्यानाग्रा देवताको इदं नमः ओम श्री रामाय स्वाहा कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात् स्वाहा ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात् स्वाहा ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात् स्वाहा ॐ श्री रामाय स्वाहा ॐ श्री रामाय स्वाहा ॐ श्री रामाय स्वाहा ॐ श्री रामाय स्वाहा इदं श्रीरामचंद्राय इदं नमः स्वाहा ॐ सर्वं
विक्रमसि सहस्रदारं देवत्वा सविता प्रमातु वपो पवित्रेण शतदारेण सुत्वा कामदुःख स्वाहा ओम अग्ने यन्मे तन्मा ऊनं तन्मा प्रुणः ओम वेदा मे देव सविता आददातु ओम वेदा मे देवी सरस्वती आददातु ओम वेदा मे अश्विनो देवा वदन्तं पुष्करस्नुजौ ओम वैश्वशताय ओम यद्देवे ओम कर्णास्तु कायशमिति ओम जानामि पूजन विसर्जनं न जानामि चमस्वा परमेश्वर मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देवराक्षरपदाभ्रष्टं मात्राहीनं च यद्भवेत् तन्मादपूर्वभागं तच्च वेदान्तरेष्यत् स्मरणादेव तद्विश्वा सम्पूर्णं स्यादिति श्रुति सम्पूर्णं स्यादिति श्रुतः ॐ अनन्ताय सहस्ररूपे सहस्रनामे पुरुषाय सहस्रकोटियुगाभ्यां परिपालयन्तः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात् सिद्धामेनां यशःप्रज्ञा विद्यां पुष्टिं श्रियं बलं तेजमायुष्यमारोग्यं देहि देहव्यवहारः तेजमायुष्यमारोग्यं देहि
ज्ञान विकास विद्या ब्रह्म परा ओम जय भगवती नित्य निर्मल मलहारी चरण रहस्य प्रदायिनी चरण रहस्य प्रदायिनी सर्वविघ्नकारी ओम जय भगवती रागदेश विदारिणी कारिणी मोर सदा भवदयहारिणी तारिणी भवदयहारिणी तारिणी परमानंद प्रदा ओम जय भगवती आसुर भाव विनाशिनी नादिनी तमरजनी दैवी सद्गुणदायिनी दैवी सद्गुणदायिनी हरिरसिका भजनी ओम जय भगवती समता जागति गावनी हरिमुख की वाणी सकल शास्त्र की स्वामिनी सकल शास्त्र की स्वामिनी त्रुटियों की रानी ओम जय भगवती दया सुधा भरतामय मातु कृपा की जय हरिपद प्रेम दान कर हरिपद प्रेम दान कर
तटस्थ चिन्तये देवी सर्वाभरणपूजिताम् प्रेम पदनिस्तारो इदन्न मम सार्थक प्रत्येको मे व्यवहारो हाथ जोड़ झुकाय मस्तक वंदना हम कर रहे नाथ करुणा रूप करुणा आप की सब पर रहे प्रभु आप की सब पर रहे रूपक हो हमारे नाम उज्ज्वल कीजिए शोलु देवे चरपत को मानसिक देवा मंत्र पुष्पांजलि मंत्र पुष्पांजलि నేను ఎప్పుడు వాళ్ళు Amin.